साधवेदसे सुनवामसो ममराति यतो निदातिवेदाः स नः पर्षदति दुर्गाणि विश्वा न वे वसिन्धुम् दुरितात्यग्निः अग्निवर्णां तपसा ज्वलन्तिं वैरोचनीं कर्मफलेषु दृष्टां दुर्गां देवे गुं शरणमः प्रपद्ये सुतरसितरसे नमः अग्ने त्वं अस्मान् स्वस्ति भिरति दुर्गाणि विश्वा स पृथ्वी बहुलाना उर्वि भवातोकायतनयायशयोः विश्वानि नो दुर्गः जातवेदसिन्धुं न ना वा पर्शे अग्ने अत्रिवन्मनसाघृणा नो ओस्माकम् बोध्यविता तनूना नृतनाजितगुं सहमानमुग्रमग्नि परमा सजस्ता आता स नः पर्षदतिदुर्गाणि विश्वा क्षमधेवो अतिदुरितात्यग्निः रत्नो शिकमीड्यो अध्वरेषु सना च सत्से स्वाञ्च आग्ने तनुवं विप्रयस्वास्मभ्यन्तसौभगमा यजस्वा गोभिर्जुष्मयुजो निषिक्तं तवे एद्रविष्णु रनुसंचरेम नाकस्य पृष्ठमभिसंवसानो लोकैह मादयन्ता ओम कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गे प्रचोदया आता। ॐ शान्ति शान्ति शान्तिः